ॐ श्री दुर्गायै नमः। अथ देव्याः कवचम्। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, चामुण्डा देवता, अङ्गन्यासोक्तमातरो बीजं, दिग्बन्धदेवतास्तत्त्वं, श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन पाठे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां, यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं, देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति, कूष्माण्डेति चतुर्थकं, पञ्चमं स्कन्दमातेति, षष्ठं कात्यायनीति च, सप्तमं कालरात्रीति, महागौरीति चाष्टमं, नवमं सिद्धिदात्री च, नवदुर्गाः प्रकीर्तिता। उक्तानेतानि नामानि ब्रह्मणे महात्मना, अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे, विषमे दुर्गमे चैव भ्राता शरणं गता। न तेषां जायते किञ्चिदशुभं रणसङ्कटे, नापदं तस्य पश्यामि शोकदुःखभयं नहि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। एतां स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्थातु चामुण्डा वाराही महिषासना, ऐन्द्रीगस्समारूढा वैष्णवी करुणासना, माहेश्वरी वृषारूढा कौमारी शिखिवाहना, लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया, श्वेतरूपधरा देवी ईश्वरी वृषवाहना, ब्राह्मी हंसमारूढा सर्वाभरणभूषिता, इत्येता मातरः सर्वा सर्वयोगसमन्विता, नानाभरणशोभाढ्या नानारत्नोपशोभिता, दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला, शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं, खेटकं तोमरं चैव परशुं पाशमेव च, कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं, दैत्यानां देहनाशाय भक्तानामभयाय च, धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे, महाबले महोत्साहे महाभयविनाशिनी, त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी, प्राच्यां रक्षत मामेन्द्री आग्नेयामग्निदेवता, दक्षिणेवत वाराही नैऋत्यां खड्गधारिणी, प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी, उदीच्यां पादकौमारी ऐशान्यां शूलधारिणी, ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद्वैष्णवी तथा, एवं दश दिशो रक्षे चामुण्डा सौवाहना, जया मे चाग्रतः पातु विजया पातु पृष्ठितः, अजिता वामपार्श्वे तु दक्षिणे चापराजिता, शिखामुद्योतिनी रक्षे दुमामूर्धिनि व्यवस्थिता, मालाधरे ललाटे च भ्रुवौ रक्षे यशस्वनी, त्रिनेता च भूर्मध्ये यमघण्टा च नासिके, शङ्खने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी, कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी, नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका, अधरे चामृतकला जिह्वायां च सरस्वती, दन्तान्नक्षत कौमारी कण्ठदेशे तु चण्डिका, घण्टिकां चित्रघण्टा च। महामाया च तालुके। कामाशी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी। स्कन्धयोः खड्गनी रक्षे बाहु मे वज्रधारिणी। हस्तयोर्दण्डनी रक्षेत् दम्बिका चाङ्गुलीषु च। नखाञ्छुलेश्वरी रक्षेत् कुक्षौ रक्षे कुलेश्वरी। स्तनौ रक्षे महादेवी मनः शोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेत् गुह्यां गुह्येश्वरी तथा। पूतना कामिकामेडं गुदे महिषवाहिनी। कट्यां भगवती रक्षेत् जानिनी विन्ध्यवासिनी। जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयो नारसिंहे च पादपृष्ठे तेजसी। पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी। नखान् दृष्टा कराली च केशा चैवोर्धकेशिनी। रोमकोपेशि कौवेरी त्वचं वागीश्वरी तथा। रक्तमज्जावशामासान्य स्तिमेदांसि पार्वती। अनन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखेन गज्वाला वेद्या सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षे छायां सत्रेश्वरी तथा। अहङ्कारं मनोबुद्धिं रक्षन् मे धर्मधारिणी। प्राणापानौ तथा व्याना उदानं च समानकं। वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा। आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी। यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी। गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके। पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी। पन्थानां शुभता रक्षेन् मार्गं सेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पदमेकं न गच्छेतु यदच्छेदुपमात्मनः। कवचेनावृतो नित्यं यत्र यत्रैव गच्छति। तत्र तत्रार्थलाभस्य विजयः सर्वकामिकः। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं। परमेश्वरमतुलं प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोके भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्याः कवचं देवानां विदुर्लभं। यः पठेत् प्रियतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः। देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः। जीवेत् वर्षशतं साग्रमपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूताभिस्फोटकादयः। स्थावरं जङ्गमं चैव कृत्रिमं चावियद्विषाम्। अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचराः खेचराश्चैव जलजा शोकपदेशिकाः। सहजा कुलजा माला डाकिनी शाकिनी तथा। अन्तरिक्षचरा घोरा डाकनिश्च महाबला। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा। ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनातस्य कवचे हृदि। मानोन्नतिर्भवेराज्ञस्तेजो वृद्धिकरं परं। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा। यावत् भूमण्डलं धत्ते सशैलवनकाननं तावतिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी। देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यां महामाया प्रसादतः। लभते परमं रूपं शिवेन सह मोदते। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिता। उक्तानेतानि नामानि ब्रह्मणे महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्राता शरणं गता। न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। एस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। एतां स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्रिगस्समारूढा वैष्णवी करुणासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला। शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी। त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षत मामेन्द्री आग्नेयामग्निदेवता दक्षिणेवत वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पादकौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद्वैष्णवी तथा। एवं दश दिशो रक्षे चामुण्डा सौवाहना जया मे चाग्रतः पातु विजया पातु पृष्ठितः अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षे दुमामूर्धिनि व्यवस्थिता मालाधरे ललाटे च भ्रुवौ रक्षे यशस्विनी। त्रिनेता च भूर्मध्ये यमघण्टा च नासिके शङ्खने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी। कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षत कौमारी कण्ठदेशे तु चण्डिका। घण्टिकां चित्रघण्टा च महामाया च तालुके तामासी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे। नलिकां नलकूबरी। स्कन्धयोः खड्गनी रक्षे बाहुमे वज्रधारिणी हस्तयोर्दण्डनी रक्षेत् दम्बिका चाङ्गुलीषु च नखाञ्छुलेश्वरी रक्षेत् कुक्षौ रक्षे कुलेश्वरी। स्तनौ रक्षे महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यां गुह्येश्वरी तथा पूतना कामिकामेडं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जाननी विन्ध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयो नारसिंहे च पादपृष्ठे तेजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान् दृष्टा कराली च केशा चैवोर्धकेशिनी रोमकोपेशि कौवेरी त्वचं वागीश्वरी तथा रक्तमज्जावशामासान्य स्तिमेदांसि पार्वती अनन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखेन गज्वाला वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायां सत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षन् मे धर्मधारिणी प्राणापानौ तथा व्याना उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजमस्यैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां शुभता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेदुपमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभस्य विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोके भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्याः कवचं देवानां विदुर्लभं यः पठेत् प्रियतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूताभिस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चाभियद्विषाम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजा शोकपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदि मानो नतिर्भुवैराग्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं धत्ते सशैलवनकाननं तावतिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं। महामाया प्रसादतः। लभते परमं रूपं शिवेन सह मोदते। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिता। उक्तानेतानि नामानि ब्रह्मणे महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्राता शरणं गता। न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। एतां स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्रिगस्समारूढा वैष्णवी करुणासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला। शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी। त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षत मामेन्द्री आग्नेयामग्निदेवता दक्षिणेवत वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पादकौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद्वैष्णवी तथा। एवं दश दिशो रक्षे चामुण्डा सौवाहना। जया मे चाग्रतः पातु विजया पातु पृष्ठितः अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षे दुमामूर्धिनि व्यवस्थिता मालाधरे ललाटे च भ्रुवौ रक्षे यशस्वनी। त्रिनेता च भूर्मध्ये यमघण्टा च नासिके शङ्खने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी। कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षत कौमारी कण्ठदेशे तु चण्डिका। घण्टिकां चित्रघण्टा च महामाया च तालुके कामाशी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वहि कण्ठे नलिकां नलकूबरी। स्कन्धयोः खड्गनी रक्षे बाहु मे वज्रधारिणी हस्तयोर्दण्डनी रक्षेत् दम्बिका चाङ्गुलीषु च नखाञ्छुलेश्वरी रक्षेत्। कुक्षौ रक्षे कुलेश्वरी, स्तनौ रक्षे महादेवी मनः शोकविनाशिनी, हृदये ललिता देवी उदरे शूलधारिणी, नाभौ च कामिनी रक्षेत् गुह्यां गुह्येश्वरी तथा, पूतना कामिकामेडं गुदे महिषवाहिनी, कट्यां भगवती रक्षेत् जाननी विन्ध्यवासिनी, जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी, गुल्फयो नारसिंहे च पादपृष्ठे तु तैजसी, पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी, नखान् दृष्टा कराली च केशा चैवोर्धकेशिनी, रोमकोपेशि कौवेरी त्वचं वागीश्वरी तथा, रक्तमज्जावशामासान्य स्तिमेदांसि पार्वती, अनन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी, पद्मावती पद्मकोशे कफे चूडामणिस्तथा, ज्वालामुखेन गज्वाला वेद्या सर्वसन्धिषु, शुक्रं ब्रह्माणि मे रक्षे छायां सत्रेश्वरी तथा, अहङ्कारं मनोबुद्धिं रक्षन् मे धर्मधारिणी, प्राणापानौ तथा व्याना उदानं च समानकं, वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना, रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी, सत्त्वं रजमस्यैव रक्षेन्नारायणी सदा, आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी, यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी, गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके, पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी, पन्थानां शुभता रक्षेन् मार्गं सेमकरी तथा, राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता, रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी, पदमेकं न गच्छेतु यदच्छेदुपमात्मनः, कवचेनावृतो नित्यं यत्र यत्रैव गच्छति, तत्र तत्रार्थलाभस्य विजयः सर्वकामिकः, यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं, परमेश्वरमतुलं प्राप्स्यते भूतले पुमान्, निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः, त्रैलोके भवेत् पूज्यः कवचेनावृतः पुमान्, इदं तु देव्याः कवचं देवानामपि दुर्लभं, यः पठेत् प्रियतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः, देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः, जीवेत् वर्षशतं साग्रमपमृत्युविवर्जितः, नश्यन्ति व्याधयः सर्वे लूताभिस्फोटकादयः, स्थावरं जङ्गमं चैव कृत्रिमं चाभियद्विषाम्, अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले, भूचराः खेचराश्चैव जलजा शोकपदेशिकाः, सहजा कुलजा माला डाकिनी शाकिनी तथा, अन्तरिक्षचरा घोरा डाकनिश्च महाबला, ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा, ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः, नश्यन्ति दर्शनातस्य कवचे हृदि मानो नतिर्भवेराज्ञस्तेजो वृद्धिकरं परं, यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले, जपेत सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा, यावत् भूमण्डलं धत्ते सशैलवनकाननं, तावतिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी, देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं, प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः, लभते परमं रूपं शिवेन सह मोदते।